लक्ष्मी उपैतमान् देवतः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमद्यं ददातु मे शुक्तिभासाम्बलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहो अबोधिमसमद्यं च सर्वान्नतमे गृहात् गन्धद्वारां दरादर्श्यां नित्यपुष्टाङ्गरीशनीं ईश्वरेगो सर्वभूतानां स्वामी होपयश्रीं चन्द्रां प्रभासां यस्साद्वन्तीं श्रीं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य त्वां त्वान्तरे आदित्यपर्णे तपसा जाता वनस्पतिष्ठवृक्षादबिल्वः तस्य फलानि तपसा नन्दमायान्तरायास्य बाह्याः लक्ष्मीः उपैतमान् देवतः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमद्यं ददातु मे शुक्तिभासाम्बलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहो अबोधिमसमर्द्यं च सर्वान्नतमे गृहात् विभूते ओम यो वैदां ब्रह्मणा वेदा अमृतेनां पुरां पुरी तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददः यो भागं देवेभ्यो विदधाज्जायन् परचन्द्रमाश्चरति दीर्घमायुः मनोहनमन्कोले ममिषं विदत्वाः व्यासा पद्मासनस्तां विपुलकटे पन्वीरः वर्तमानविनुकः इत्यवनगणाद शतं देव शरदा वर्धमाना इत्यविनिगमो भवति शतमिति शतं दीर्घमायुः मरुदयेन मरुदाप्नोति येन मे ज्वलतेन मे इमो दिव्यदूपादिवासिता शतं देव शरदा वर्धमाना इत्यविनिगमो भवति शतमिति शतं दीर्घमायुः मरुदयेन मरुदाप्नोति तेन मे ज्वलतेन मे शोधपानीयात् ओं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय